ॐ नमो भगवते वासुदेवाय। अथ द्वितीयोऽध्यायः। नारद उवाच। भ्रातर्येवं विनिहते हरिणा क्रोडमूर्तिना हिरण्याकशिपो राजन् पर्यातप्यदृशाशुचा। आह चेदमृषा गूढः सन्दष्टदशनच्छदः कोपोज्ज्वलद्भ्यां चक्षुर्भ्यां निरीक्षन् धूम्रमम्बरम्। करालदंष्ट्रोग्रदृष्ट्या दुष्प्रेक्ष्य भ्रुकुटीमुखः शूलमुद्यम्य सदसि दानवानिदमब्रवीत्। भो दानवदैतेया द्विमूर्धस्त्रक्षशम्बर शतबाहो हयग्रीव नमुचे पाक इल्बल। विप्रचित्ते मम वचः पुलोमन् सकुनादयः शृणुतानन्तरं सर्वे क्रीतामासु माचिरम्। सपत्नैर्घातितः क्षुद्रैः भ्राता मे दयितः सुहृत् पाष्टिग्राहेण हरिणा समेनाप्युपधाविनैः। तस्य त्यक्तस्वभावस्य घृणीर्मायावनौकसः भजन्तं भजमानस्य बालस्येव स्थिरात्मनः। मच्छूलभिन्नग्रीवस्य भूरिणा रुधिरेण वै रुधिरप्रियं तर्पयसि भ्रातरं मे गतव्यथः। तस्मिन् कूटेः ते नष्टे कृतमूले वनस्पतौ विटपा इव शुष्यन्ति विष्णुप्राणादिवौकसः। तावद्यात्रिभुवं यूयं विप्रक्षत्रसमेधितां सूदयध्वं तपोयज्ञ स्वाध्याय व्रतदानिनः। विष्णुर्द्विज क्रियामूलो यज्ञो धर्ममयः पुमान् देवर्षि पितृभूतानां धर्मस्य च परायणम्। यत्र यत्र द्विजा गावो वेदावर्णाश्रमः क्रियाः तं तं जनपदं यात सन्दीपयत भ्रश्चत। इति ते भर्तृनिर्देश मादाय शिरसाधृताः तथा प्रजानां कदनं विदधु कदनप्रियाः। पुरग्राम व्रजोद्यान क्षेत्रारामाश्रमाकरान् कीटखर्वटघोषांश्च ददहुः पत्तनानि च। केचित् खनित्रैर्विवधुः सेतुप्राकारिगोपुरान् आजीव्यांश्चिच्च दुर्वृक्षान् केचित् परशुपाणयः प्रादहन् शरणान्यन्ये प्रजानां ज्वलितोन्मुखैः। एवं विप्रकृते लोके दैत्येन्द्रानुचरैर्मुहुः देवं देवः परित्यज्य भुवि चेरुरलक्षिताः। हिरण्यकशिपुर्भ्रातुः सम्परेतस्य दुःखितः कृत्वा कटोदकादीनि भ्रातृपुत्रान् सान्त्वयत्। शकुनिं संवरं धृष्टं भूतिसन्तापनं रकम् कालिनाभं महानाभं हरिश्मश्रुमथोत्कचम्। तन्मातरं रुषा भानुं दितिं च जननीं गिरा श्लक्ष्णया देशकालज्ञ इदमाह जनेश्वर। हिरण्यकशिपुरुवाच। अम्बाम्बां हि वधूः पुत्रा वीरं मार्हति शोचितुं रिपोरभिमुखे श्लाघ्या सूराणां वध ईप्सितः। भूतानामिह संवासः प्रपायामिव सुव्रते दैवेनैकत्र नीतानां उन्नीतानां स्वकर्मभिः। नित्ये आत्मव्ययः शुद्धः सर्विगः सर्ववित्परः धत्ते सावात्मनो लिङ्गं मायया विसृजन् गुणान्।
यथाम्भसा प्रचलता सर्वोऽपि चला इव चक्षुषा भ्राम्यमाणेन दृश्यते चलति विभुः एवं गुणैर्भ्राम्यमाणे मनस्य विकलः पुमान् याति तत्साम्यतां भद्रे ह्यलिङ्गो लिङ्गवानिव एष आत्मा विपर्यासो ह्यलिङ्गे लिङ्गभाविना एष प्रिया प्रियैर्योगो वियोगः कर्म संसृतिः सम्भवश्च विनाशश्च शोकश्च विविधः स्मृतः अविवेकश्च चिन्ता च विवेका स्मृतिरेव च अत्राप्युदाहरन्तीमितिहासं पुरातनं यमस्य प्रेतबन्धूनां संवादं तं निबोधत ओषि नरेशभूतराजा सुयज्ञ इति विश्रुतः सपत्नैर्निहतो युद्धे ज्ञातयस्तमुपासत विशीर्णरत्नकवचं बिभ्रष्टाभरणस्रजं शरनिर्भिन्नहृदयं शयानमसृगाबिलं प्रकीर्णकेशं ध्वस्ताक्षं रभसादष्टदच्छदं रजः कुण्ठिमुखाम्भोजं छिन्नायुधभुजं रथे उसी नरेन्द्रं विधिना तथा कृतं पतिं महिष्यः प्रसमीक्ष्य दुःखिताः हताः स्मनाथेति करैरुरोभ्रसं ग्रन्थ्यो मुहुस्तत्पदयोरुपापतन् रुदत्य उच्चैर्दयिताङ्घ्रिपङ्कजं सिञ्चन्त्यस्त्रैः कुचकुङ्कुमार्णैः विष्टस्ति केशाभरणाः सुचम्रणं सृजन्ति आक्रन्दनया विलेपिरे अहो विधात्रा करुणेन नः प्रभो भवान् प्रणीतो द्रगगोचरां दशाम् उशीनराणामसि वृत्तिदः पुरा क्रतोऽधुना येन शुचां विवर्धनः त्वया कृतज्ञेन वयं महीपते कथं विनाश्यामि स्वत्वमेन ते तत्रानुयानं तव वीरपादयोः शुश्रूषतीनां दिशि यत्र यास्यसि एवं विलपतीनां वै परिगृह्य मृतं पतिम् अनिच्छतीनां निर्हार मर्कोस्तं सन्न्यवर्तत तत्र ह प्रीतिबन्धूनां माश्रित्य परिदेवितम् आहेतान् बालिको भूत्वा यमः स्वयमुपागतः यमुवाच अहो अमीषां वै साधिकानां विपश्यतां लोके विधिं विमोहः यत्रागतस्तत्र गतं मनुष्यं स्वयं सधर्मा अपि शोचन्त्य पार्थम् अहो वयं धन्यतमा यदत्र त्यक्ताः पितृभ्यां न विचिन्तयामः अभक्ष्यमाणा अविलाव्रकादिभिः सरक्षिता रक्षति यो हि गर्भे य इच्छे एषः सृजतीतमव्ययो य एव रक्षत्य बलुम्पते च यः तस्यावलाः क्रीडनमाहुरीसतुश्चराचरं निग्रहसङ्ग्रहे प्रभुः पथिच्युतं तिष्ठति तिष्ठिरक्षितं ग्रहे स्थितं तद्विहितं विनश्यति जीवत्यनाथोऽपि तदीक्षितो वने ग्रहेऽपि गुप्तोऽस्ति हतो न जीवति भूतानि तैस्तैर्निजयोनिकर्मभिर्भवन्ति काले न भवन्ति सर्वशः न तत्र आत्मा प्रकृतावपि स्थितस्तस्या गुणैरन्यतमो निबध्यते इदं शरीरं पुरुषस्य मोहजं यथा पृथक् भौतिकमीयते ग्रहम् यथौदकैः पार्थिवतैजसैर्जनः कालेन जातो विकृतो विनश्यति यथा नलो दारुषु भिन्न ईयते यथा निलो देहि गतः पृथक् स्थितः यथा नभः सर्वगतं न सज्जते तथा पुमान् सर्वगुणाश्रयः परः सुयज्ञो नन्वयं शेते मूढाय मनो शोचथ यः श्रोतायोऽनुवक्तेः स न दृश्येत कर्हिचित् न श्रोतानानुवक्तायं मुख्योऽप्यत्र महानसुः यस्त्वहेन्द्रियवानात्मा स चान्यः प्राणदेहयोः भूतेन्द्रियमनोलिङ्गान् देहानुच्चावचान् विभुः भजत्युत्सृजति ह्यन्नस्तच्चापि स्वेन तेजसा यावल्लिङ्गान्वितो ह्यात्मा तावत् कर्म निबन्धनं ततो विपर्ययः क्लेशो
मायायोगोऽनुवर्तते वितथा विनिवेशोऽयं यद्गुणेष्वर्थदृग्वचः यथा मनोरथः स्वप्नः सर्वोमैन्द्रियकं रसा अथ नित्यमनित्यं वा नेहे शोचन्ति तद्विदः नान्यथा शक्यते कर्तुं स्वभावः शोचितामिति लुब्धको विपिने कश्चित् पक्षिणां निर्मितोऽन्तकः वितत्य जालं विदधे तत्र तत्र प्रलोभयन् पुल्लिङ्गमिथुनं तत्र विचरत् समदृश्यत तयोः पुल्लिङ्गी सहसा लुब्धकेन प्रलोभिता सा सज्जत् सिचस्तन्त्यां महिषी कालयन्त्रिता पुल्लिङ्गस्तां तथापन्नां निरीक्ष्य भृशदुःखितः स्नेहादकल्पः कृपणां पर्यदेवयत् अहो अकरुणो देवः स्त्रिया करुणया विभुः कृपणं मानुशोचन्त्या दीनया किं करिष्यति कामं नयतु मां देवः किमर्थेनात्मनो हि मे दीनेन जीविता दुःख मनेन विधुरायुषा कथं त्वजातिपक्षास्तान् मातृहीनान् विभर्म्यहम् मन्दभाग्याः प्रतिछन्ते नीडे मे मातरं प्रजाः एवं पुल्लिङ्गं विलपन्तमारात् प्रिया वियोगातुरमसु कण्ठं सा एव तं सा पुनिकः सरेण बिभ्यादिकालप्रहितो विलीनः एवं यूयमपश्यन्त्य आत्मापायमबुद्धयः नैनं प्राप्स्यथ शोचन्त्यः पतिं वर्षशतैरपि हिरण्यकशिपुरुवाच बाल एवं प्रवदति सर्वे विस्मितचेतसः ज्ञातयो मे निरे सर्वो मनित्या मयथोत्थितं यम एतदुपाख्याय तत्रैवान्तर्धीयत ज्ञातयोऽपि सुयज्ञस्य चक्रुर्यत्साम्परायिकं ततः शोचति मायोऽयं परं चात्मानमेव च क आत्मा कः परो वात्र सूयः पारक्य एव वा स्वपराभिनिवेशेन विना ज्ञानेन देहिनाम् नारदवाच इति दैत्यापतेर्वाक्यं तितिराकर्ण्य सस्नुषा पुत्रे शोकं चला त्यक्त्वा तत्त्वे चित्तमधारयत्। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे दितिशोकापनयनं नाम द्वितीयोऽध्यायः। श्रीकृष्णार्पणमस्तु।